जगज्जालपालं गणत्कण्डमालं शरच्चन्द्रपालं महादैत्यकालं नभोनीलकायं दुरावारमायं सुबद्मासहायं भजेऽहं भजेऽहम् सदाम्बोधिवासं कलत्पुष्पहासं जगत्सन्निवासं सदादित्यभासं कदा चक्रशस्त्रं लसद्बीदवस्त्रं हसच्चारुवक्त्रं भजेऽहं भजेऽहम् रमाकण्डहारं श्रुतिव्रातसारं जलान्तर्विहारं तराभारहारम् चिदानन्दरूपं मनोजस्वरूपं हृदानेकरूपं भजेऽहं भजेऽहम् जराजन्महीनं परानन्दवीनं समाधानलीनं सतैवानवीनं जगजन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेऽहं भजेऽहम् कृतां नायकानं कदाधीशयानं विमुक्तेर्निदानं हरारादिमानम् स्वभक्तानुकूलं जगद्वृक्षमूलं निरस्तार्थशूलं भजेऽहं भजेऽहम् समस्दामरेशं द्विरेभावकेशं जगद्बिम्बलेशं हृदाकाशवेशम् सदा दिव्यदेहं विमुक्ताहिलेहं सुवैकुण्ठकेऽहं भजेऽहं भजेऽहम् सुरालीबलिष्ठं त्रिलोकीवरिष्ठं गुरूणां करिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं भवाम्बोधितीरं भजेऽहं भजेऽहम् रमावामभागं तलालग्ननागं हृदादीनयागं कदा रागरागम् मुनीन्द्रैः सुरैः सम्भरितं गुणौकैरधीतं भजेऽहं भजेऽहम् इदं यस्तु नित्यं समादाय सिद्धं भडेदष्टकं कण्ठहारं मुरारे सविष्णोर्विशोगं ध्रुवं यादि लोकं जराजन्मशोगं पुनर्विन्दते नो। ఇది శ్రీ పరమహంస స్వామి బ్రహ్మానంద విరసితం శ్రీ హరిస్తోత్రం.